संस्कृतरसिकेभ्यः महाराष्ट्रं नाम्नैव महत्ता ज्ञायते अस्य प्रदेशस्य। इदं नाम विद्या कला शौर्यादिभिः खलु अर्थवत् कृतम् अस्ति कतिपयैः सत्पुरुषैः। अत्र कलापुरं नाम नगरम् अस्ति यत् अधुना सर्वे जानन्ति कोल्हापुर इति नाम्ना। तस्मादपि पूर्वम् अस्य नाम आसीत् करवीरपुरम्, यत् अत्रस्था देवी अम्बा इत्यस्याः पराक्रमस्य सूचकम् अस्ति। कथनस्य तात्पर्यं तु एतद् यत् महाराष्ट्रस्य मानबिन्दुः इव एतद् नगरम् अधुनापि गौरवपदं भूषयति। स्मरणेन एव मनः मे धावति एव तत्र गन्तुं। तर्हि आगच्छन्तु, वयं सर्वे सह एव यात्रां कुर्मः, मनसा एव।